संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व भाग में हमने स्म जोड़ने पे वर्तमान काल का क्रियापद भूतकाल का अर्थ कैसे देता है इसका अभ्यास किया। इस भाग में हम उसके बारे में और अभ्यास करके आगे बढ़ेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां स्वागतम्। पूर्वतन पाठे वयं स्म इत्यस्य विषये अभ्यासं कृतवन्तः। गच्छति स्म, पठति स्म, लिखति स्म। अहं मार्गे गच्छामि स्म, एकः सर्पः आगतः। अहं लिखामि स्म, मम सखी आगतवती। एतादृश अन्य उदाहरणानि वदन्ति वा? के वदन्ति? हस्तम् उपरि कुर्वन्तु। भवती वदतु। मन्दिरे पूजा प्रचलति स्म। उत्तमम्। बकासुरः सम्यक् खादति स्म। उत्तमम्। ह्यः अहं चित्रमन्दिरे चित्रं पश्यामि स्म। उत्तमम्। क्रीडाङ्गणे बालाः सर्वे क्रीडन्ति स्म। गतदिने अहं ग्रन्थालये पठामि स्म। ह्यः अहम् उपहारगृहे भोजनं करोमि स्म। उत्तमम्। कुम्भकर्णः सम्यक् निद्रां करोति स्म। भवान् वदति वा? मम पिता वित्तकोशे कार्यं करोति स्म। अन्यः भवान् वदतु। विवेकानन्दः सम्यक् भाषणं करोति स्म। उत्तमम्। बाल्ये अहम् अधिकं क्रीडामि स्म। बाल्ये मम अनुजा अधिकं रोदनं करोति स्म। रावणः अधिकं युद्धं करोति स्म। उत्तमम्। शकुनी वञ्चनं करोति स्म। समीचीनम्। अहम् एकवचने वाक्यं वदामि, भवन्तः बहुवचने परिवर्तयन्तु। यथा बालकः गच्छति स्म, बालकाः गच्छन्ति स्म। बालकः गच्छति स्म, बालकाः गच्छन्ति स्म। छात्रः पठति स्म, छात्राः पठन्ति स्म। गायकः गायति स्म, गायकाः गायन्ति स्म। सेवकः कार्यं करोति स्म, सेवकाः कार्यं कुर्वन्ति स्म। शिक्षकः पाठयति स्म, शिक्षकाः पाठयन्ति स्म। अहं लिखामि स्म, वयं लिखामः स्म। पुनः वदन्तु। वयं लिखामः स्म। अहं श्लोकं वदामि स्म, वयं श्लोकं वदामः स्म। अहं हसामि स्म, वयं हसामः स्म। अहम् उपविशामि स्म, वयं उपविशामः स्म। अहं खादामि स्म, वयं खादामः स्म। अहं पश्यामि स्म। वयं पश्यामः स्म। उत्तमम्। सुधाखण्डः अस्ति, सुधाखण्डः अस्ति। सुधाखण्डः भग्नः अभवत्, सुधाखण्डः भग्नः अभवत्, अभवत्। हस्ते किम् अभवत्? क्षतः क्षतः अभवत्। श्रीविद्यायाः हस्ते क्षतः अभवत्। भवत्याः स्नानम् अभवत् वा? आम्, मम स्नानम् अभवत्। भवत्याः भोजनम् अभवत् वा? आम्, मम भोजनम् अभवत्। भवत्याः पूजा अभवत् वा? आम्, मम पूजा अभवत्। भवत्याः जन्मदिनम् अभवत् वा? मम जन्मदिनं न अभवत्। न अभवत्, अभवत्। भवतः परीक्षा अभवत् वा? न, मम परीक्षा न अभवत्। भवतः पठनम् अभवत् वा? आम्, मम पठनम् अभवत्। भवतः लेखनम् अभवत् वा? आम्, मम लेखनम् अभवत्। भवतः विवाहः अभवत् वा? न, मम विवाहः न अभवत्। भवतः निद्रा अभवत् वा? आम्, मम निद्रा अभवत्। समीचीनम्। इदानीम्
अभवत् इति शब्दम् उपयुज्य वाक्यानि वदन्तु। वदन्ति वा? राज्योत्सवः न अभवत्। इति वदतु। स्वातन्त्र्यदिनाचरणम् अभवत्। भारतदेशः स्वतन्त्रम् अभवत्। स्वतन्त्रः अभवत्। पुनः वदतु। भारतदेशः स्वतन्त्रः अभवत्। उत्तमम्। मम अनुजस्य जन्मदिनं न अभवत्। दसरा उत्सवः अभवत्। मम विद्यालये वार्षिकोत्सवः अभवत्। उत्तमम्। यः मार्गे अपघातम् अभवत्। अपघातः अभवत्। पुनः वदतु। यः मार्गे अपघातः अभवत्। उत्तमम्। भारते प्लास्टीकरणः अभवत्। उत्तमम्। रक्षाबन्धन उत्सवः अभवत्। उत्तमम्। इदानीम् अहं वर्तमानकाले वाक्यं वदामि। भूतकाले परिवर्तनं कुर्वन्तु। यथा कार्यक्रमः भवति, कार्यक्रमः अभवत्। कार्यक्रमः भवति, कार्यक्रमः अभवत्। शिरोवेदना भवति, शिरोवेदना अभवत्। तस्य ज्ञानोदयः भवति, तस्य ज्ञानोदयः अभवत्। मम आनन्दः भवति, मम आनन्दः अभवत्। तस्याः दुःखं भवति, तस्याः दुःखम् अभवत्। तस्य पश्चात्तापः भवति, तस्य पश्चात्तापः अभवत्। हुआ, हो गया। इस अर्थ में अभवत क्रियापद का प्रयोग किया जाता है। यह भू धातु का लंग लकार प्रथम पुरुष एक वचन का रूप है। वयम् इदानीम् एकं नूतन शब्दयोजन अभ्यासं कुर्मः। विष्णुदेव उत्तिष्ठतु, कृपया आगच्छतु, किञ्चित् गृह्णातु। सः मम पुस्तकं पठितवान्। वदन्तु। सः मम पुस्तकं पठितवान्। अर्थः अभवत् वा? सः मम पुस्तकं पठितवान्। इदानीं सः इति शब्दस्य स्थाने, एतत् स्थाने अन्यशब्दस्य प्रयोगः करणीयः। उदाहरणार्थं गणेशः मम पुस्तकं पठितवान्। सः स्थाने अन्यशब्दस्य प्रयोगः करणीयः। वदन्ति वा? गणेशः मम पुस्तकं पठितवान्। अन्य उदाहरणं वदतु। नरेन्द्रः मम पुस्तकं पठितवान्। उत्तमम्। शङ्करः मम पुस्तकं पठितवान्। विनोदः मम पुस्तकं पठितवान्। गोपालः मम पुस्तकं पठितवान्। गिरीशः मम पुस्तकं पठितवान्। महेशः मम पुस्तकं पठितवान्। उत्तमं। भवान् वदतु। रामः मम पुस्तकं पठितवान्। कृष्णः मम पुस्तकं पठितवान्। उत्तमं। रमेशः मम पुस्तकं पठितवान्। भवान् वदतु। गिरीशः मम पुस्तकं पठितवान्। भवान् वदतु। श्रीकृष्णः मम पुस्तकं पठितवान्। कृष्णः श्रीकृष्णः। उत्तमम्। इदानीं मम इति शब्दस्य स्थाने अन्यशब्दः योजनीयः। उदाहरणार्थं सः भवतः पुस्तकं पठितवान्। सः गिरीशस्य पुस्तकं पठितवान्। वदन्ति वा? वदतु। सः अक्षयस्य पुस्तकं पठितवान्। उत्तमं। सः श्राव्यस्य पुस्तकं पठितवान्। श्राव्यायाः। सः श्राव्यायाः पुस्तकं पठितवान्। उत्तमं। सः गिरीशस्य पुस्तकं पठितवान्। सः कस्य पुस्तकं पठितवान्? उत्तमं। सः तव पुस्तकं पठितवान्। सः धन्यायाः पुस्तकं पठितवान्। सः सहनायाः पुस्तकं पठितवान्। सः तस्य पुस्तकं पठितवान्। उत्तमं। सः रामस्य पुस्तकं पठितवान्। उत्तमं। सः विवेकस्य पुस्तकं पठितवान्। उत्तमं। सः कृष्णस्य पुस्तकं पठितवान्। सः अच्युतस्य पुस्तकं पठितवान्। सः एतस्य पुस्तकं पठितवान्। उत्तमं। सः अध्यापकस्य पुस्तकं पठितवान्। सः कृष्णस्य पुस्तकं पठितवान्। उत्तमं।
इदानीं पुस्तकस्थाने अन्यशब्दं वदन्तु। उदाहरणार्थं सः मम कथां पठितवान्। सः मम कथां पठितवान्। पुस्तकस्थाने अन्यशब्दः योजनीयः। वदन्ति वा? भवान् वदतु। सः मम ग्रन्थं पठितवान्। उत्तमम्। सः मम उत्तरं पठितवान्। सः मम पद्यं पठितवान्। उत्तमम्। सः मम कादम्बरीं पठितवान्। सः मम उपन्यासं पठितवान्। सः मम टिप्पणीं पठितवान्। उत्तमम्। सः मम प्रश्नं पठितवान्। प्रश्नं पठितवान्। भवती वदतु। सः मम गद्यं पठितवान्। सः मम कथां पठितवान्। सः मम काव्यं पठितवान्। सः मम ग्रन्थं पठितवान्। सः मम लेखं पठितवान्। भवती वदतु। सः मम गद्यं पठितवान्। गद्यं मम पत्रिकां पठितवान् इत्यादि। सः मम कवनं पठितवान्। उत्तमम्। सः मम दिनचरीं पठितवान्। उत्तमम्। सः मम कवितां पठितवान्। उत्तमम्। इदानीं पठितवान् इति स्थाने अन्यशब्दं वदन्तु। यथा सः मम पुस्तकं लिखितवान्। भवान् वदति। सः मम पुस्तकं दत्तवान्। उत्तमम्। सः मम पुस्तकं चोरितवान्। उत्तमम्। सः मम पुस्तकं नीतवान्। उत्तमम्। सः मम पुस्तकं दृष्टवान्। दृष्टवान्। उत्तमम्। हा। सः मम पुस्तकं लेखितवान्। लिखितवान्। अस्तु। सः मम पुस्तकं स्थापितवान्। ओ। सः मम पुस्तकं गृहीतवान्। उत्तमम्। सः मम पुस्तकं पाठितवान्। सः मम पुस्तकं प्रेषितवान्। उत्तमम्। हा। सः मम पुस्तकं नाशितवान्। ओ। सः मम पुस्तकं खादितवान्। छात्रः ग्रन्थालयं गच्छति, पुस्तकं पठति। छात्रः ग्रन्थालयं गत्वा पुस्तकं पठति। पुस्तकं पठति, निद्रां करोति। पुस्तकं पठित्वा निद्रां करोति। स्नानं करोति, पूजां करोति। स्नानं कृत्वा पूजां करोति। श्लोकं वदति, क्षीरं पिबति। श्लोकम् उक्त्वा क्षीरं पिबति। गच्छति, गत्वा। पठति, पठित्वा। लिखति, लिखित्वा। छात्रः विद्यालयं गच्छति। छात्रः विद्यालयं गच्छति। अनन्तरं पाठं पठति। अत्र वाक्यद्वयमस्ति। छात्रः विद्यालयं गच्छति, अनन्तरं पाठं पठति। एकवाक्यं कुर्मः। छात्रः विद्यालयं गच्छति, गत्वा। छात्रः विद्यालयं गत्वा पाठं पठति। पुस्तकं पठति, गृहपाठं लिखति। पुस्तकं पठित्वा गृहपाठं लिखति। गच्छति, गत्वा। पठति, पठित्वा। लिखति, लिखित्वा। खादति, खादित्वा। क्रीडति, क्रीडित्वा। पतति, पठित्वा। वदति, उक्त्वा। करोति, कृत्वा। शृणोति। श्रुत्वा। उत्तमम्। अहम् इदानीं वाक्यद्वयं वदामि। योजयित्वा एकवाक्यं वदन्तु। उदाहरणार्थं बालकः गृहपाठं लिखति, निद्रां करोति। गृहपाठं लिखित्वा निद्रां करोति। वदन्तु। बालकः गृहपाठं लिखित्वा
लिखित्वा निद्रां करोति। सत्यं वदति महापुरुषः भवति। सत्यं उक्त्वा महापुरुषः भवति। मंदिरं गच्छति देवं नमति। मंदिरं गत्वा देवं नमति। स्नानं करोति पूजां करोति। स्नानं कृत्वा पूजां करोति। दुर्गुणं त्यजति सज्जनः भवति। दुर्गुणं त्यक्त्वा त्यक्त्वा त्यजति त्यक्त्वा दुर्गुणं त्यक्त्वा सज्जनः भवति। इदानीं गत्वा पठित्वा लिखित्वा एतादृश शब्दान् उपयुज्य वाक्यानि वदन्तु। अहं दूरदर्शनं दृष्ट्वा क्षीरं पिबामि। उत्तमम्। अहं चलनचित्रं दृष्ट्वा नृत्यामि। भवान् वदतु। काकः नदीं गत्वा जलं पिबति। अहं विद्यालयं गत्वा पाठं पठामि। उत्तमम्। गत्वा, पठित्वा, लिखित्वा, ये सब क्त्वा प्रत्ययान्त अव्यय है। जब एक ही कर्ता दो काम करता है तो पहले काम के आगे यह प्रत्यय जोड़ा जाता है। जैसे चंद्रभूषणः कार्यालयं गत्वा कार्यं करोति। इस वाक्य में चंद्रभूषण कार्यालय जाता है और वह ही काम करता है, इसीलिए पहली जो क्रिया है जाना, इसके बाद क्त्वा प्रत्यय जोड़ा गया है, जैसे गत्वा। वयम् इदानीम् एकं सुभाषितं शृणुमः। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिः तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिः तस्य करोति किम्। कलिः तस्य करोति किम्। अस्माभिः श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। यस्य हृदयं सदयम् अस्ति, सदयं दयापूर्णम् अस्ति। यस्य भाषितं, भाषितं वचनं सत्यभूषितम् अस्ति, सत्यपूर्णम् अस्ति। यस्य शरीरं परहिते निरतम् अस्ति, कायः शरीरं, यस्य शरीरं सर्वदा परहिते अन्यस्य हिते निरतम् अस्ति, तादृशस्य पुरुषस्य कलिः किं करोति? किमपि कर्तुं न शक्नोति। तादृशस्य पुरुषस्य उपरि कलेः प्रभावः न भवति। जिस मनुष्य का हृदय दयालु हो, जिसकी वाणी सत्यपूर्ण हो और जिसका शरीर हमेशा दूसरों के लिए ही समर्पित हो, ऐसे महापुरुष का कली भी बाल बांका नहीं कर सकता। अहम् इदानीम् एकां कथां वदामि, श्रद्धापूर्वकं शृण्वन्तु। एकः भिक्षुकः अस्ति। भिक्षुकः प्रतिदिनं भिक्षाटनं करोति। प्रतिगृहं गच्छति, भवती भिक्षां देहि इति वदति। गृहिणी भिक्षां ददाति। भिक्षारूपेण किं किं ददाति? अन्नं ददाति, धनं ददाति, पुरातनवस्त्रं ददाति।
भिक्षुकः भिक्षां स्वीकरोति। आहारः अस्ति, अन्नमस्ति, भिक्षुकः खादति, वस्त्रमस्ति, धरति। भिक्षुकस्य गृहं नास्ति। भिक्षुकः धर्मशालायां वासं करोति। भिक्षाटन अनन्तरं भिक्षुकः धर्मशालां गच्छति। भिक्षुकस्य समीपे एकं ताम्रपात्रम् अस्ति। भिक्षाटनानन्तरं धनमस्ति, भिक्षुकः किं करोति? ताम्रपात्रे स्थापयति। आहारं खादति, धनं ताम्रपात्रे स्थापयति। किञ्चित् कालानन्तरम् एतत् ताम्रपात्रं पूर्णं भवति। तदा भिक्षुकः विचारं करोति, बहु धनमस्ति, किं करोमि इति। सः चिन्तयति, अहं काशीनगरं गच्छामि, विश्वनाथस्य दर्शनं करोमि। काशीनगरे विश्वनाथः अस्ति, विश्वनाथस्य दर्शनं करोमि, पुण्यं सम्पादयामि इति भिक्षुकः चिन्तयति। भिक्षुकः ताम्रपात्रं स्वीकृत्य काशीनगरं गच्छति। ताम्रपात्रमस्ति, स्यूते ताम्रपात्रमस्ति। ताम्रपात्रं स्वीकृत्य भिक्षुकः काशीनगरं गच्छति। काशीनगरे एका नदी अस्ति। का नदी जानन्ति? काशीनगरे गंगा नदी अस्ति। प्रवासकारणतः भिक्षुकस्य शरीरं मलिनम् अस्ति। भिक्षुकः चिन्तयति, अहं प्रथमं स्नानं करोमि, अनन्तरं देवदर्शनं करोमि इति भिक्षुकः चिन्तयति। किन्तु स्यूते ताम्रपात्रमस्ति। स्नानसमये भिक्षुकः ताम्रपात्रं कुत्र स्थापयति? यदि नदीतीरे स्थापयति, चोराः नयन्ति। अन्यस्य हस्ते ददाति, परिचयः नास्ति, विश्वासः नास्ति। भिक्षुकः बहु विचारं करोति। नदीतीरे सर्वत्र सिकताः सन्ति। सिकताः। भिक्षुकः सिकतासु एकं गर्तं करोति। तत्र ताम्रपात्रं स्थापयति, उपरि सिकतां प्रसारयति। पुनः चिन्तयति, स्नानानन्तरम् अहं कथं जानामि ताम्रपात्रं कुत्र अस्ति इति? सिकतानां वर्णः सर्वत्र समानवर्णः। पुनः चिन्तयति, एकम् उपायं करोति। सिकताभिः सह एकं शिवलिङ्गं करोति। सिकताभिः एकं शिवलिङ्गं करोति। नमस्कारं करोति, पूजां करोति, नमस्कारं करोति। निश्चिन्ततया स्नानार्थं गच्छति। चिन्ता नास्ति, शिवलिङ्गम् अस्ति, अधः ताम्रपात्रम् अस्ति इति भिक्षुकः चिन्तयति। किञ्चित् कालानन्तरं तत्र अन्य एक यात्रिकः आगच्छति। अनेक यात्रिकः आगच्छति। सः पश्यति, नदीतीरे एकं शिवलिङ्गम् अस्ति। नद्याम् एकः स्नानं करोति। सः यात्रिकः चिन्तयति, अहो, काशीनगरे एका पद्धतिः अस्ति। प्रथमं शिवलिङ्गनिर्माणम्, अनन्तरं गङ्गास्नानम् इति यात्रिकः चिन्तयति। सः अपि एकं शिवलिङ्गं करोति, स्नानार्थं गच्छति। बहु जनाः आगच्छन्ति। सर्वेपि एकैकं शिवलिङ्गं कुर्वन्ति, स्नानार्थं गच्छन्ति। पश्यन्तु, जनाः अत्र शिवलिङ्गं कुर्वन्ति, स्नानार्थं गच्छन्ति। किञ्चित् कालानन्तरं भिक्षुकस्य स्नानं समाप्तं भवति। भिक्षुकः नदीतीरम् आगच्छति। पश्यति, सर्वत्र शिवलिङ्गानि। अत्र पश्यति शिवलिङ्गं, तत्र पश्यति शिवलिङ्गं, सर्वत्र शिवलिङ्गानि सन्ति। भिक्षुकः स्वेन कृतं शिवलिङ्गं
ज्ञातुं न शक्नोति तस्य ताम्रपात्रं नष्टं भवति। तदा भिक्षुकः कारणं चिन्तयति। भिक्षुकः बहु बुद्धिमान् अस्ति। सः कारणं चिन्तयति। लोकः गतानुगतिकः अस्ति। एकः गच्छति, अन्यः अनुसरणं करोति, कारणं न चिन्तयति। तद् कारणतः मम ताम्रपात्रं नष्टम् अभवत् इति भिक्षुकः चिन्तयति। एकं श्लोकं वदति, गतानुगतिको लोकः न लोकः पारमार्थिकः, गंगासैकतलिंगेन नष्टं मे ताम्रभाजनम् इति वदति। कथायाः अर्थं ज्ञातवन्तः वा? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः।